नमस्ते। सम्प्रति वार्ताः श्रूयन्तां। प्रवाचकः डॉक्टर मारार्जी। प्रधानवार्ताः। पाकिस्तान राष्ट्रे पूर्व प्रधान सचिवः इम्रान् खान महोदयः 14 वर्षदण्डनीतिम् अलभत। भारतस्य समुद्रोत्पन्ननिर्याते सर्वकालवर्धना। वयनाड भूस्खलने नष्टं गतानां पुनरधिवासं वर्षेऽस्मिन् सम्भवेत्। विदेशीयानामपि भारतीय वित्तालयेषु भारतीयरूप्यायां विनिमयं कर्तुम् अनुमतिं ददाति। वार्ताः सविस्तरेण। वन्यमृगाणाम् आक्रमणात् सञ्जातस्य नष्टपरिहारसंख्यां वर्धयितुं राज्यसर्वकारेण निश्चितम्। काननविभागस्य अनुदेशः सर्वकारेण तत्त्वात् अङ्गीकृतं च। 35% वर्धनां नष्टपरिहाररूपेण भविष्यतीति काननमन्त्री श्री ए.के. शशीन्द्रन् माध्यमप्रवर्तकान् उदबोधयत्। बेङ्गलूरुदेशेषु मुखावरणधारिणः अक्रमकारिणः वित्तालयं प्रविश्य नालिकाशस्त्रेण भीषयित्वा 12 कोटि मूल्यतः सुवर्णधनानि अपाहरन्। अन्ताराष्ट्रव्यापारेषु विदेशेषु रूप्यकस्य मूल्यं प्रोत्साहयितुं केन्द्रीय रिसर्व् वित्तालयः विदेशीनामपि भारतीय वित्तालयेषु रूप्याविनिमयम् आरब्धुम् अनुमतिम् अदात्। वयनाड देशेषु भूस्खलने नष्टं गतानां पुनरधिवासम् एकस्मिन् वत्सरे एव सम्भवेत् इति केरल गवर्नर श्री राजेन्द्र विश्वनाथ आर्लेकर् प्रख्यापितवान्। नोर्का केयर इति नाम्ना समग्र आरोग्य परिरक्षा पद्धतिरपि चालयतीति स्वयं प्रस्तावितवान्। ऐषमे आर्थिकवर्षे भारतस्य समुद्रोत्पन्ननिर्यातं 60 कोटि रूप्यकाणाम् उपरि आगतः इति केन्द्रीय धनवित्तमन्त्रालयस्य प्रस्तावः। अतीतवर्षादपेक्ष्य 3% वर्धना अस्मिन् वर्षे अजायत च। लोजिस्टिक्स् मेखलायां कोच्चिन् देशेषु 200 कोटि रूप्यकाणां निक्षेपम् आगच्छतीति व्यवसायमन्त्री श्री पी राजीव वार्तासम्मेलने सूचितवान्। प्रमुख भूक्रयविक्रयदारः अमेरिकन् संघः पनट्टोनी आलुवा देशेषु एडयार् प्रदेशे तदर्थं भूमिम् अलभत च। धन्यवादः।